तत्र वाचं समर्पयामि। वाचम्यानन्तरं परिमलपत्र पुष्पाणि समर्पयामि। देवता रक्षां धारयामि। नमस्करोमि यजमान्याः। उन्नत अधिकाराभिवृद्धिरस्तु, मङ्गलानि भवन्तु, सकलविध शत्रुबाधा निवारणद्वारा उत्तरोत्तराभिवृद्धिरस्तु, मङ्गलानि भवन्तु। रक्षां धारयामि। नमस्करोमि। यो वेदादोस्वर प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरिः। नमो राधपतये, नमो गणपतये, नमः प्रपदपतये। नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्तं चतुर्हस्तं वाशवं कुशधारणं सुसज्जवरदं विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पैः समोदितं भक्तानां देवं जगत्कारणं आविर्भूतं तस्तामकृते पुरुषात्मजं। महालक्ष्मी महेश्वरी शारदा भुवनेश्वरी नित्यं वर्तते सौभाग्यम् आयुपुत्र एव च आगताय सुख संपत्तिः। महागणपति महालक्ष्मी महासरस्वती तव दर्शनादु। पीठारोहण महोत्सव देवस्य वायस्य मारोग्यमानीह धान्यं धनं ಅಧ್ಯಕ್ಷರು ಬಂದಿರಪ್ಪ. ಫೋಟೋ ತಗೊಳ್ಳಿ, ಫೋಟೋ ತಗೊಂಬಿಡಿ, ಬೇಗ ಟೈಮ್ ಆಗ್ತದೆ. ದಯವಿಟ್ಟು ಸ್ವಲ್ಪ ಅಭಿಮಾನಿಗಳು ಜಾಗ. ಸ್ವಲ್ಪ ದಾರಿ ದಾರಿ ದಾರಿ। लेट करो ना, हाँ, सबको बढ़िया। शुरू हुआ। ಸರ್, ಬನ್ನಿ। आ जाओ।